श्री रामचंद्र स्तुतिः। नमामि भक्तवत्सलम् कृपालुशीलकोमलम्, भजामि ते पदाम्बुजम् ह्यकामिनां स्वधामदम्। निकामश्यामसुन्दरम् भवाम्बुवार्धिमन्दरम्, प्रफुल्लकञ्जलोचनम् मदादिदोषमोचनम्। प्रलम्बबाहुविक्रमम् प्रभो अप्रमेयवैभवम्, निषङ्गचापसायकम् धरं त्रिलोकनायकम्। दिनेशवंशमण्डनम् महेशचापखण्डनम्, मुनीन्द्रचित्तरञ्जनम् सुरारिवृन्दभञ्जनम्। मनोजवैरिवन्दितम् ह्यजादिदेवसेवितम्, विशुद्धबोधविग्रहम् समस्तदूषणापहाम्। नमामि जानकीपतिम् सुखाकरं सतां गतिम्, भजे सशक्तिसानुजम् शचीपतिप्रियानुजम्। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः, पतन्ति नो भवार्णवे विकर्तवीचिसङ्कुले। विविक्तवासिनः सदा भजन्ति मुक्तये मुदा, निरस्य हीन्द्रियादिकम् प्रयान्ति ते गतिं स्वकम्। त्वमेकमद्भुतं प्रभुम् निरीहमीश्वरं विभुम्, जगद्गुरुं च शाश्वतम् तुरीयमेव केवलम्। भजामि भाववल्लभम् सुयोगिनां सुदुर्लभम्, स्वभक्तकल्पपादपम् समस्तसेव्यमन्वहम्। अनूपरूपभूपतिम् नतोऽहमुर्विजापतिम्, प्रसीद मे नमामि ते पदाब्जभक्तिदेहि मे। पठन्ति ये स्तवं त्विदम् सदादरेण ते पदम्, व्रजन्ति नात्र संशयम् त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्रस्तुतिः।